शरणम्। संजीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवण त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषा द्युसदां सदा विजयताम् आचन्द्रतारारुणम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम् वन्दे भारतमातरम्। स्वधाम्ना काण्डेन प्रतिहततमस्काण्डमनिशम् सुधासद्भ्यग्दृग्भ्याम् अनितविनयिच्छात्रनिकरम् मुधा कुर्वत् श्रेष्ठप्रतिभटवचो हेतुरहितम् निधायान्तर्वन्दे हयवदनरूपम् हृदि गुरोः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। हरिः ओम्। वयं सर्वेपि श्री रुक्मिणी पाण्डुरङ्गयोः अमायक भक्ताः। अस्माकं मनसि माया नास्ति। ज्येष्ठाः यद्वदन्ति तत् शृणुमः। निःशब्दं तिष्ठन्तु इत्युक्ते तिष्ठामः। जय इति वदन्तु श्रीकृष्ण रुक्मिणी श्रीकृष्ण पाण्डुरङ्ग भगवान् की इति वदन्तु इत्युक्ते वदामः। शृण्वन्तु इत्युक्ते शृणुमः। पश्यन्तु इत्युक्ते पश्यामः। ध्यानं कुर्वन्तु इत्युक्ते ध्यायामः। मन्त्रान् सर्वान् संस्कृतेनैव श्रावितवन्तः। वयं श्रद्धया श्रुतवन्तः। न ज्ञायते मन्त्रस्य अर्थः उच्यताम् इति कोऽपि प्रश्नं न कृतवान्। अतः वयं भारतदेशे ये स्मः ते सर्वेपि संस्कृतभाषा ज्ञानिनः एव। अस्माकं संस्कृतभाषा भिन्नभाषा न भवति। मातृभाषा यथा तेलुगु भाषा भवति तथैव संस्कृतभाषा अपि तेलुगु भाषा एव संस्कृतभाषा, संस्कृतभाषा एव तेलुगु भाषा। भेदः नास्ति। त्रिलिङ्गभाषा एव संस्कृतभाषा। लिङ्गत्रयं भवति। संस्कृतभाषायाः भाषायां पुंलिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गम् इति लिङ्गत्रयमस्ति। एवमेव अस्माकमपि भारतदेशस्य प्रथमस्थाने अत्र त्रिलिङ्गाणप्रान्ते त्रीणि लिङ्गानि सन्ति। कालेश्वरलिङ्गमेकं, राजेश्वरलिङ्गमेकं, श्रीशैलेश्वरलिङ्गमेकम्, एकं त्रीणि वर्तते। अतः त्रिलिङ्गाणप्रान्तमपि त्रिलिङ्गप्रान्तमेव। अनन्तरं द्राक्षाराममपि योजितवन्तः। श्रीकालहस्ती क्षेत्रमपि योजितवन्तः। विश्वेश्वरं तत्रापि काशी विश्वेश्वरं योजितवन्तः। एवं अनन्तरं केदारनाथमपि योजितवन्तः।
ये सर्वलिंगानि सर्वाणि मिलित्वा भारतदेशे मध्यलिंगक्षेत्रं वर्तते अस्माकं त्रिलिंगानक्षेत्रम्। अत्र एतत् विशेषं जानाति भगवान् श्रीकृष्णः। अतः त्रिलिंगस्थाने विद्यमान कन्या मम आवश्यकी इति चिन्तनं कृतवान्। अहम् उत्तर भारते मथुरा क्षेत्रे अहम् उत्पन्नः। कृष्णस्य संकल्पः, कृष्णः एवम् आलोचनं कृतवान्। अहम् उत्तरक्षेत्रे अस्मि, मथुरक्षेत्रे अस्मि। काशीनगरस्य वृद्धिरभवत्, अयोध्यानगरस्यापि वृद्धिरभवत्। इदानीम् आन्ध्रजनाः एव मथुराक्षेत्रस्यापि वृद्धिं करिष्यन्ति इति चिन्तनं कृत्वा मथुराक्षेत्रस्य वृद्धिरपि अस्माभिरेव कर्तव्या, वृन्दावनक्षेत्रस्य वृद्धिरपि अस्माभिः कर्तव्या इति आलोच्य त्रिलिङ्गाणजनसम्बन्धं कर्तुम् आलोचनं कृतवान् भगवान्। त्रिलिङ्गाणक्षेत्रे एकं स्थानं वर्तते कुण्डिननगरम्। कुण्डिननगरं कुत्र अस्ति? विदर्भप्रान्ते। विदर्भप्रान्तः कुत्र अस्ति? बीदर् समीपे। बीदर् इति जानन्ति वा? बीदर् क्षेत्रं, बीदर् क्षेत्रं जानन्ति वा न जानन्ति वा? जानन्ति। पश्यन्तु संस्कृत अत्र एतत् मासाईपेट जनाः सर्वेपि संस्कृतपुरुषाः, संस्कृतमहिलाः, संस्कृतभक्ताः। अतः बीदर् क्षेत्रे सर्वेपि वयं बीदर् क्षेत्रं जानीमः। विदर्भक्षेत्रे एव कुण्डिननगरं वर्तते। रुक्मिणी वा सत्यभामा वा? अत्र रुक्मिणी वा? रुक्मिणी वा? एषा रुक्मिणी, प्रथमपत्नी रुक्मिणी एषा अत्र वर्तते। अत्र सदाशिवपेट इति अस्ति खलु भवत् शिवशिरस्य गृहसमीपे ब्रह्मानन्दतीर्थस्वामिनां पट्लूरि माणिक्यसोमयाजिनां तत्र निवासस्थानं, जन्मस्थानं, वृद्धिस्थानं एवं सर्व कार्यस्थानम्। इदानीं ब्रह्मस्वभवनमिति तस्य तस्य वृद्धिस्थानम् इदानीं काशीक्षेत्रेपि अस्ति। अतः तादृश पवित्रक्षेत्रे यत् कार्यं करोति तत् पट्लूरु जन्मस्थानं वर्तते। तत्रैव समीपे कुण्डिननगरं वर्तते, कोण्डापुरमिति वदन्ति इदानीं। तत्र कोण्डापुरमेव पूर्वराजधानी, विदर्भदेशस्य राजधानी कोण्डापुरं, कुण्डिननगरम्। अत एव वयं त्रिलिङ्गाणप्रान्तजनाः सर्वेपि अत्र सर्वेपि रुक्मिणी अस्मदीया, रुक्मिणी अस्मदीया, रुक्मिणी भिन्ना वा? अस्मदीया। त्रिलिङ्गाणप्रान्तीया रुक्मिणी अत्रैव विवाहं कर्तुं मनसा चिन्तितवती। नारदमहर्षिः एषः नारदमहर्षिः अत्र सञ्चारं कुर्वन् सर्वदापि भीष्मकमहाराजः कुत्र अस्ति? अत्र अस्ति। उत्तिष्ठतु। महाभीष्मः भयङ्कररूपम्। अतः भीष्मकमहाराजः अस्ति। भीष्मकमहाराजस्य पुत्री अभवत्। भीष्मकमहाराजस्य समीपे नारदमहर्षिः आगतः, एवं गतः भवति, आगतः भवति, गतागतं करोति। तदानीं बहुवारं हे रुक्मिणी, हे भीष्मकमहाराज, भवतः पुत्र्याः योग्यः वरः अस्ति, अङ्गीकरोति वा? अङ्गीकरोमि इति उक्तवान्। तर्हि कः योग्यः वरः इत्युक्ते श्रीकृष्ण एव। श्रीकृष्ण एव भवतः पुत्र्याः योग्यः वरः। ओ तथैव तथैव। किन्तु एतस्य भीष्मकमहाराजस्य पुत्रः, ज्येष्ठपुत्रः वर्तते रुक्मी। रुक्मी एषः नाङ्गीकरोति। मम मित्रं वर्तते शिशुपालः, शिशुपाल एव मम मित्रम्, अतः स एव रुक्मिण्याः वरः इति वादं करोति। अनन्तरं रुक्मरथः, रुक्मकेशः, रुक्म इत्यादयः सर्वेपि अग्रजस्य वचनं जयतु जयतु वदन्तु। अग्रजस्य वचनं, अग्रजस्य वचनं, एतत् सर्वं बलात्कारः। अग्रजस्य वचनं, रुक्मी वचनम् इष्टं नास्ति। किन्तु रुक्मी रौद्री, रौद्री नाम रौडी। अतः
रौडीजनस्य वचनं सर्वेपि शृण्वन्ति अतः एतस्य रुक्मिणः वचनं सर्वेपि अस्तु अस्तु शिशुपाल एव भवतु इति निश्चयं कृतवन्तः। तदानीम् अमायिका एषा रुक्मिणी किं करोति एकं वृद्धं ब्राह्मणं कृत्वा कुत्र अस्ति वृद्धब्राह्मणः अत्र वर्तते पारायणे अस्ति अतः एषः अस्ति अमायकम् एकं वृद्धं ब्राह्मणम् आहूय हे ब्राह्मण रुक्मिणी देवी वदति शृणोतु सावधानं हे ब्राह्मण मम अन्या गतिर्नास्ति अतः त्वमेव गतिः ब्राह्मणः सर्वदेवता मम पिता उक्तवान् ब्राह्मणः देवता इति मम पितामहः उक्तवान् ब्राह्मणः देवता इति मम अन्य गतिर्नास्ति ग्रामेषु यदि ब्राह्मणः नास्ति तर्हि अस्माकं संस्कारकारकः कोऽपि न भवति अतः आन्ध्रप्रान्ते सर्वत्रापि ब्राह्मणाः सर्वेपि ग्रामं त्यक्त्वा भाग्यनगरम् आगतवन्तः हैदराबाद आगतवन्तः अतः आन्ध्रप्रान्ते सर्वत्रापि ब्राह्मण अभावेन क्रैस्तवमतं बहु आगतं किन्तु त्रिलिङ्गाणस्थाने क्रैस्तवमतम् अधिकं न आगतं तत्र कारणं किमित्युक्ते ब्राह्मण पूजा भवति ब्राह्मण गौरवं भवति ब्राह्मण अर्चकत्वं भवति ब्राह्मण पौरोहित्यं भवति ब्राह्मणः सर्वत्र मार्गदर्शकः भवति किन्तु तादृश क्षेत्रम् एतत् इति रुक्मिणी वदति अहं न वदामि रुक्मिणी वदति हे ब्राह्मण विप्रोत्तम कृपया मम वचनं शृणोतु शृणोति वा मनः सावधानमस्ति वा सावधानमस्ति श्रवणं श्रूयते वा सम्यक् शृणोमि शृणोति वा सम्यक् शृणोमि बाधिर्यं नास्ति वा बाधिर्यं किमपि नास्ति बाधिर्यं नास्ति तर्हि सावधानं शृणोतु श्रुत्वा गुणान् भुवनसुन्दर श्रुत्वा गुणान् भुवनसुन्दर शृण्वतां ते निर्विश्य कर्णविवरैः हरतोऽङ्गतापम् रूपं दृशां दृशिमताम् अखिलार्थलाभम् त्वय्यच्युत आविशति चित्तमपत्रपम् वदन्तु सर्वे श्रुत्वा गुणान् भुवन सुंदर श्रुत्वा गुणान् भुवन सुंदर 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 श्रुत्वा गुणान् भुवन सुंदर शृण्वतां ते निर्विश्य कर्णविवरैः हरतोऽङ्गतापम् हे भुवन सुंदर प्रभो श्री कृष्ण त्वं भुवन सुंदर सर्वलोक सुंदरः वन सुंदर भू त्यजामः चेदपि भुवं त्यजामः चेदपि भवान् वन सुंदरः वने अरण्ये सुंदरत्वं रामावतारे दर्शितवान् वन सुंदरः त्वं शूर्पणखापि आगत्य आहाहा अतीव सुंदरः एषः इति रामेण सह विवाहं कर्तुम् ऐच्छत् शूर्पणखा अतः तादृशः वनसुन्दरः नरसिंहस्वामी अस्माकं क्षेत्रे सर्वत्रापि प्रसिद्धः अतः भू वा अपि द्वयमपि त्यजामः न सुन्दर महाभयंकर इत्यर्थः अतः भयंकर हे भयंकर स्वरूप नरसिंहस्वामी स्वरूप
ఏ వనసుందర శ్రీరామ స్వరూప ఏ భువన సుందర శ్రీకృష్ణ స్వరూప అహం తవ గుణాన్ శ్రుతవాన్ ते गुणाः निरन्तरं मम पितुः समीपे अहं बहुवारं श्रुतवान् श्रुत्वा अहं मम कर्णे प्रविश्य अतीव आनन्दं जनयन्ति मम शरीरपीडां निवारयन्ति मम पातकं निवारयन्ति भगवद्गुणस्मरणेन भगवद्गुणश्रवणेन भगवद्गुण चिंतनेन शारीरकं वाचिकं मानसिकं सर्वमपि तापम् अहं निवारयामि श्रुत्वा गुणान् भुवन सुंदर शृण्वतां ते श्रुत्वा गुणान् भुवन सुंदर शृण्वतां ते श्रुत्वा गुणान् सुंदर शृण्वतां ते निर्विश्य कर्ण विवरैः हरतोऽङ्गतापम् रूपं दृशां दृशिमताम् अखिलार्थलाभम् रूपं दृशां दृशिमताम् अखिलार्थलाभं त्वय्यच्युत आविशति चित्तमपत्रपं मे त्वय्यच्युत आविशति चित्तमपत्रपं मे त्वय्यच्युत आविशति चित्तमपत्रपं मे त्वय्यच्युत आविशति चित्तमपत्रपं मे। हे अच्युत अहं मम हृदयात् बहिष्कर्तुं प्रयत्नं करोमि किन्तु हे अच्युत मम हृदयात् न बहिर्गच्छति भवान् अच्युतः त्वम् अतः दृशां दृशिमताम् अखिलार्थलाभं दृशां दृशिमतां नेत्रवतां सर्वेषामपि अखिलार्थलाभं भवतः दिव्यस्वरूपम् अतः तद्दृष्ट्वा मम चित्तं लज्जां त्यक्त्वा भवन्तमेव शरणं प्राप्नोति। सर्वजनानां पक्षे कामातुराणां न भयं न लज्जा मम भयं नास्ति मम लज्जा नास्ति कृष्ण अहं भवतः पत्नी एव भवितुमर्हामि अहं भवतः एव पत्नी भवितुमर्हामि वदन्तु एकवारं हे कृष्ण मम लज्जा नास्ति त्वमेव गतिः त्वमेव पतिः मम पतिः अस्ति समीपे किन्तु मूलपतिः भवान् गतिर्भर्ता प्रभुः साक्षी निवास शरणं सुहृत् गतिर्भर्ता प्रभुः साक्षी निवास शरणं सुहृत्। अतः भवानेव गतिः भवानेव पतिः इति एषा रुक्मिणी माता प्रार्थनां कृतवती। का त्वा मुकुन्द महति कुल भवतः कुलं मम कुलं समानं शीलं स्वभावः अहं कृष्णमेव इच्छामि कृष्णः अपि रुक्मिणीमेव इच्छति अन्य स्वभावः नास्ति केवलं सत्यभामा विवाहः केवलं नाटकं किन्तु अष्टमहिषी कल्याणं केवलं नाटकं षोडशसहस्र स्त्री कल्याणं केवलं नाटकं केवलं मम प्राणप्रिया रुक्मिणी इति कृष्णः वदति। एवं कृष्णः एव मम प्राणप्रियः इति वदति। वयं राधा इति वदामः राधा प्रेममयी राधा प्रेममयो हरिः इति किन्तु राधा अपि रुक्मिण्याः एव अंशः अतएव तादृशं प्राधान्यं वर्तते। अतः तादृश रुक्मिणी सा प्रार्थना कुलं समानं शीलं समानं रूपं सुन्दरः त्वम् अहमपि सुन्दरी कुलशील रूप विद्या
तव या विद्या वर्तते मम सा विद्या वर्तते अतः कुलशील रूप विद्या वयः సమానం వయః నాకంటే నువ్వు 6 ఏళ్ళు చిన్న కృష్ణ చిన్న కాదు పెద్ద కృష్ణ నాకంటే 6 ఏళ్ళు కనీసం 6 ఏళ్ళు ఉండాలి 18 ఏళ్ళు చిన్నగా ఉన్నా కూడా పెళ్లి చేసుకోవచ్చు 18 ఏళ్ళు ఉన్నా కూడా పెళ్లి చేసుకోవచ్చు అని శాస్త్రం చెబుతుంది కాబట్టి నాకు నీకు వయస్సు చాలా సమానంగా ఉంది 6 ఏళ్లే తేడా అతః షడ్వర్ష భేదః అస్తి వయో ద్రవిణ ధనం భవాన్ ఉత్తర దేశాధికారి చేత్ అహం దక్షిణ దేశాధికారిని ఇది ఉక్తవతి రుక్మిణి धाम स्टेटस इति वदामः धाम स्थायी तस्थायी भवतः स्थायी सर्वलोक प्रियत्वं स्थायी मम स्थितिः सर्वलोक रक्षणं मम स्थितिः इति सा रुक्मिणी साक्षात् प्रार्थितवती एतादृशीं प्रार्थनां श्रुत्वा एषः महोदयः अधिकं भाषणं करोति तर्हि कृष्णः न शृणोति भवान् अधिक भाषणं न करोतु गत्वा शीघ्रम् अहं गच्छामि इति उक्तवान् एषः गतवान् कृष्णं प्रति उक्तवान् कृष्णः आगतवान् कुण्डिनपुरम् आगतवान् कुण्डिनपुरम् इत्युक्ते तत्र दूरं भवति पाण्डुरङ्गपुरं गच्छामि रुक्मिणी पाण्डुरङ्गस्वामी कुत्र भवति पंढरीपुरक्षेत्रे तत्रापि अहं न गच्छामि अत्रैव त्रिलिङ्गानक्षेत्रे एव अत्र मासाईपेट ग्रामे मा स्वामीपेट मा साईपेट न मा स्वामीपेट मा लक्ष्मी लक्ष्म्याः स्वामी सह मा स्वामीपेट स्थाने आगतः अतः स्वयं अत्रैव आगत्य विवाहं करोति भवान् कारयतु महोदय मम कार्यान्तरमस्ति अहं गच्छामि अस्तु